अगस्त्याष्टकम् अद्य मे सफलं जन्म चाद्य मे सफलं तपः अद्य मे सफलं ज्ञानं शम्भो त्वत्पाददर्शनात् कृतार्तोऽहं कृतार्तोऽहम् कृतार्तोऽहम् महेश्वरा अद्य ते पादपद्मस्य दर्शनाद्भक्तवत्सला शिवः शम्भो शिवः शम्भो शिवः शम्भो शिवः शिवा इति व्याहरतो नित्यं दीनान्या यान्तु यान्तु मे शिवे भक्तिः शिवे भक्तिः शिवे भक्तिर्भवे भवे सधा भुया, सधा भुया, सधा भुया, सदा भूयास्तदा सदा भूयात् सुनिश्चला अजन्ममरणं यस्या महादेवान्यदैवतं मा जनिष्यतमध्वंशे जातोवाद्राग्विपद्यताम् जातस्य जायमानस्य गर्भस्तस्यापि देहिनः मा भून्मम कुले जन्मा यस्य दैवतम् वयं धन्या वयम् धन्या वयम् धन्या, धन्या जगत्त्रये आदिदेवो महादेवो यदस्मत्कुलदैवतं हरशम्भो महादेव विश्वेशामरवल्लभा शिवशङ्करसर्वात्मन्नलकण्ठनमोऽस्तु ते अगस्त्याष्टकमेतत्तु यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इत्यगस्त्याष्टकम्